अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम मनोवांछा फलप्रसाद सिद्ध्यर्थम मम इह जन्मनि पूर्वजन्मनि जन्मान्तरेव कृत कायिक वाचक मानसिक सांसर्गिक समस्त पाप क्षय निवृत्ति अर्थम मम सह कुटुंबानां जन्मलग्न चंद्रलग्न गोचारलग्न समयलग्न भावलग्न नित्यलग्न वशातु व्यवसाय समस्त क्षेत्रेषु दिन दिन अभिवृद्धि अर्थं मम कुमारस्य कुमार्त्याः उन्नतोन्नत विद्या बुद्धि उद्योग कल्याण सत्संतान सौभाग्य शुभफल प्राप्ति अर्थं मम सह समजनित तद्दोष परिहार अर्थं सुब्रह्मण्य षष्ठी पर्वदिन पुण्यकाले वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामिनः संपूर्ण अनुग्रह फलप्रसाद आगम उक्त प्रकारेण कल्याण महोत्सवं कर्म करिष्यमाणः देवता आवाहनं रक्षाबन्धनं यज्ञोपवीत अर्थं विशेष दान कन्यादानं पूर्वक सुमुहूर्ते सुलग्ने।